ध्यानम्। ॐ उद्यद्भानुसहस्रकोटिसदृशं ज्योतिर्मयं मङ्गलं तप्तकाञ्चनसन्निभम् अगणितगुणैर्पूर्णं च चिद्रूपिणं ब्रह्मा विष्णुमहेशदेवमुनिदिक्पालादिभिः सेवितं भगवन्तं पुरुषोत्तमं च परमात्मानन्दसच्चिन्मयं भूवासं करुणानिधिं नरतनुं धृत्वा महाकरुणया लोकोद्धारणकार्यहेतुजनितं श्रीसत्यलोकाधिपं वैदर्भीनिजगर्भपावनकृतं श्रीवरदराजात्मजं जीवाश्रमपतिं शङ्करप्रियसखं पद्मावतीनायकं नानावर्णसुवस्त्रशोभिततनुं श्रीभगवती वल्लभं भगवति दक्षिणसंस्थितं शिवमयं नानाद्भुतैर्हर्षदं कारुण्यामृतपूर्णवक्त्रजलजं मन्दस्मितं सुन्दरं पङ्केरुहसमकोमलाङ्घ्रियुगलं भगवत्पदं चिन्तयेत्। खम्बोमिर्जलवायुरग्निरधिपं चन्द्रार्कनेत्रं प्रभुं श्रीमूर्तिस्थितं वाञ्छितार्थवरदं लीलाविनोदप्रियं जीवन्मुक्तिप्रदं च मोक्षवरदम् आनन्दसन्दायिनं वन्देऽहं कलिकल्मषघ्नमजितं दीक्षाप्रदं चिन्मयं भक्त्या पूरितभक्तहृन्निवसितं भक्तिप्रियं भक्तिदं साक्षात्कारमहाप्रसादवरदम् एकत्वबोधप्रदम् आत्मज्ञानकरं परात्परतरं चानात्ममायाहरं तं शरणागतवत्सलं प्रणमत भगवन्तमेवाश्रये। ॐ अनन्तोऽनन्तमहिमा परश्चानन्तविक्रमः अनन्तसौख्यप्रदोऽनन्तमोक्षदो कल्मषस्तथा अतुलोऽमृतश्चैव अचञ्चलो मलोद्भुतः अन्तर्ज्योतिश्चान्तरात्मा अन्तःपूर्णान्तर्बहिस्थितः अन्तर्निष्ठो अशेषश्च अखिलात्माखिलप्राणधृत् अप्रमत्तो अघोरश्च अलङ्कारप्रियस्तथा अनन्तकल्याणगुणवान् अखण्डज्योतिस्वरूपभाक् अभीष्टानन्तफलदो अमृतभाषी अनाहतः अनन्तकरुणामूर्तिर्यो अहेतुककृपानिधिः अजस्वरूपश्चाविनाशी अमितवीर्योतिपराक्रमः अपूर्वसत्यनिष्ठश्च अनन्तगुणसागरः अनघश्चार्तिहन्तायो अखिलाभयदस्तथा अखिलेश्वरो अकामश्च अशक्तिहन्तातिसुन्दरः अक्षररूप्यच्च न प्रीतो अशेषार्तिप्रणाशनः अमृतोमितप्रभावश्च अवतारोऽध्यात्मज्ञानदः अनन्तानन्दमयोऽनन्तमहाबुद्धिस्वरूपधृत् अव्याजकरुणामूर्तिर्यो आपद्व्याधिहरस्तथा अनन्तानन्तसुखदो अप्रमेयो व्ययस्तथा अग्रगण्यो अचिन्त्यश्च अग्रपूज्योघनाशकः अवस्थात्रयविनिर्मुक्तो अन्तर्याम्यतिमेधजः अनाथनाथो धर्मज्ञो अव्यक्तोमितविक्रमः आद्यन्तरहितोऽनन्दच्छादितो मरपूजितः अघनाश्यभयोतीतो अशोकश्चादिवन्दितः अपराजितश्चात्मरूपो अभयहस्तप्रदर्शकः आश्रितेष्टप्रदश्चैव आधिव्याधिहरस्तथा अनन्तादित्यवर्चस्वी अज्ञानार्तिहरस्तथा अदृश्यो व्यक्तरूपश्च अरूपो नाथवत्सलः अमोघशक्तिराश्रितप्रीतश्चाविद्यामूलनाशकः आधारश्चानिकेतश्च आश्रितार्तिप्रभञ्जनः आपन्नार्तिविनाशी च आश्रितजनश्रीकरः आत्मविद् आदिदेवो यो आश्रितजनमुक्तिदः आनन्दरूपश्चानवद्यश्चादिपुरुषो मरप्रभुः आनन्दप्रदश्चादिनाथो आदित्यसदृशस्तथा आर्तत्राणकरश्चापद्विनाशी चात्मबोधकः आनन्दनिलयश्चापद्बन्धुरारोग्यवर्धनः इष्टदो इन्द्रवन्द्यश्च इन्द्रभोगफलप्रदः इच्छापूर्तिकरश्चैव ईप्सितार्थफलप्रदः ईश्वरो ईश्वरज्ञानसम्प्रदो ईप्सितसिद्धिदः उद्धारकृत् उषस्तेजा उदारकीर्तिरुत्तमः उद्यद्भानुसहस्राभो उद्यद्भानुसमारुणः उत्पलो उत्पलाङ्घ्रिश्च उत्पलाननसुन्दरः उत्पलवर्णोत्पलप्रीतश्चोत्पलामलकोमलः उग्रसन्तापहरणो उत्सवो ऊर्जितस्तथा एकेश्वरश्चैकनाथश्चैको एकत्वदायकः एकत्वज्ञानदश्चैक्यो एकानेकविवर्जितः। ओङ्कारकृत् ओङ्कारो ओङ्कारमङ्गलाकृतिः। ओङ्कारध्वनिमूलञ्च ओङ्कारप्रणवस्तथा। ओङ्कारज्ञो ओङ्कारमयो ओङ्काररूपी ओजकृत्। ओजपूर्णश्च ओजस्वी ओजस्तेजप्रभामयः। ओषधीनां पतिश्चौषधीनां संरक्षकस्तथा। औषध्यौषधमूर्तिश्च औषधज्ञानदायकः। ऋषिप्रीतो ऋषिर्वन्द्यो ऋषिध्येयो ऋषिप्रियः। ऋष्यादिभिः समाराध्यो ऋषिध्यानफलप्रदः। ऋषिस्थितो ऋषिश्रेष्ठो ऋषिहृत्पञ्जरः शुकः। ऋणरोगविनिर्मुक्तो ऋणरोगविनाशकः। ऋषिज्ञानप्रदो ऋषिः ऋषीणां मुक्तिदायकः। ऋषिहृत्पद्मवासी च ऋषीणां परमागतिः। कृपाकरो कृपासिन्धुर्कृपानिधिः कृपामयः। कल्क्यवतारश्च करुणाक्षो करुणाकटाक्षपावनः। कल्मषघ्नो करुणासिन्धुर्कर्मपाशविमोचनः। कलिध्वंसी कर्मसाक्षी दुष्कर्मघर्मवारकः। कल्याणगुणसम्पन्नो कलिकर्मविनाशकः। कामदकीर्तिदक्कामो कैवल्यपददायकः। कर्महन्ता कृतागग्नो कृतज्ञो कलिपूजितः। कामधेनुकलापूर्णो करुणावरुणालयः। कामव्यसनसंहन्ता कैवल्यपददायकः। कुलात्मा च कुलातीतो कुलसौख्यप्रदायकः। कुलेश्वरो कुलानन्दो कुलनिन्दातिदुर्लभः। कुतूहलो कुपुरुषघ्नो कुमतीनां तारकस्तथा। कुकर्मखण्डनश्चैव कुवलयाक्षो कुलालयः। कलिदोषनिवर्ता च कलिसंहारकार्यकृत्। कैङ्कर्यतुष्टो कैवल्यो कैवल्यानन्दरूपधृत्। खगो खगपतिर्ख्यातो खगेशो खगरूपधृत्। खलग्नो खलपापघ्नो कलोद्धारणतत्परः। गम्भीरश्च कालज्ञो ग्रहदोषादिनाशकः। गर्भकृद्गर्भधृद्गर्भो गर्भरक्षाकरस्तथा। घोरकर्म महापापः समाहरणपण्डितः। गुणात्मा गुरुमूर्तिश्च गुणार्को गुणसागरः। गुणार्णवो गुणातीतो गुणवृद्धिकरस्तथा। गर्वहन्ता गर्वमुक्तो गर्वघ्नो गर्वितदुर्लभः। गरिष्ठो गणपापघ्नो ग्रहपीडानिवारकः। चित्तरूपश्चिदानन्दो चिद्विलासो हि चिन्मयः। चित्तसाक्षी चित्तमुक्तश्चित्तसंशयनाशकः। चित्तसंशोधकश्चैव चित्तवृत्तिनिरोधकः। चित्तरूपो हि चित्तज्ञो चित्तस्थो चिन्तितार्थदः। चिन्मूर्तिश्चित्प्रकाशो यो चिदाकाशो चिदम्बरः। जगद्बीजं जगज्जीवो जगदोद्धारकस्तथा। जयप्रदो जगत्पूज्यो जयश्च जगदीश्वरः। जगदात्मा जगद्वन्द्यो जगत्कल्याणकारकः। जगत्पिता जगद्गुरुः जगद्वन्द्यपदाम्बुजः। जगन्मूर्तिर्जगत्सेव्यो जगदानन्दवर्धनः। जनार्दनो जगत्प्रीतो जिष्टुर्जितेन्द्रियस्तथा। जितरागादिद्वेषश्च जीवकल्याणकारकः। जयशीलो जितक्रोधो जीवदुःखासहिष्णुः। जगच्चित्तहरो जगद्भूषणो जगदिष्टकृत्। जगत्प्रभुर्जगत्राता जगन्मङ्गलवर्धनः। जगत्त्राणकरो जेता जगत्कर्ता जपप्रियः। जलजासनार्चितो जप्यो जयमङ्गलदायकः। तत्त्वं तत्त्वनिधानश्च तत्त्वातीतो तपोनिधिः। तत्त्वज्ञो तत्त्वमूर्तिश्च तत्त्वात्मा तत्त्वबोधकः। तत्त्वार्थज्ञानसम्पूर्णो तमो विध्वंसकस्तथा। तत्त्वनिलयो त्रिकालज्ञो तेजो दीप्तस्तपप्रियः। तापत्रयविनाशी च तपस्वी हृदि संस्थितः। दीक्षाप्रदो दीनवत्सो दीक्षाशक्तिस्वरूपभाक्। दिवाकरो दीनबन्धुर्दुर्मतिक्षयकारणम्। दिव्यो दयानिधिर्देवो दारिद्र्यदहनस्तथा। दुर्भिक्षध्वंसी दर्श्यो यो दर्शनानन्ददायकः। धर्माधारो धर्मनिलयो धनदो धनवर्धनः। ध्यानप्रकाशितध्येयो धार्मिको धर्मदर्शकः। ध्यानेश्वरो ध्यानगम्यो ध्यानमार्गपरायणः। नियमो निष्कलङ्कश्च नियमाश्रितवत्सलः। नित्यसत्त्वस्थितो नित्यो नित्यशुद्धो निरामयः। नित्यमुक्तो निष्प्रपञ्चो नित्यबुद्धो निराश्रयः। निर्भेदो नित्यपूज्यश्च निर्भयो नित्यसंस्तुतः। निर्विकारो निवृत्तश्च नित्यनीराजनप्रियः। निर्ममो निरहङ्कारो निष्कामो निश्चलस्तथा। निर्लोभो नित्यतृप्तश्च नित्यरूपो निरञ्जनः। नारायणो निवृत्तात्मा नाम सङ्कीर्तनप्रियः। निर्विघ्नो नित्यसन्तुष्टो नित्यलीलाप्रदर्शकः। निर्विकल्पो निरीहश्च नीतिज्ञो नित्यमङ्गलः। नररूपधरो नृणां वरदो नायकस्तथा नित्यसौख्यप्रदो निष्ठो निर्वाणस्थितिदायकः। निखिलो निखिलमाधुर्यो नरदुःखनिवारकः नित्योत्सवो निरातङ्को निःसंशयश्च निष्क्रियः। परब्रह्मा परञ्ज्योतिर्परममित्रं तथैव च परं प्रेमस्वरूपो यो परमं ज्ञानमेव च। परमपवित्रं च भगवान् परमात्मा परो गुरुः। परा बुद्धिः परशब्दः परात् परतरो परः फलप्रदो परन्धाम पतितोद्धारकस्तथा। परमसुन्दररूपो यो परमो पतितपावनः परेश्वरो पापहारी परमशुद्धः परात्परः। परमार्थसाधकश्चैव परमानन्दरूपधृत् परमार्थशाली परं धन्यो परं सेव्यो परन्तपः। परब्रह्मस्वरूपो यो भक्तानां सर्वसौख्यदः प्रियकृत्पुराणपुरुषो यो प्रतीत्योत्पादबोधकः प्रतीत्योत्पादनसाक्षी प्रमाणं प्रार्थनाप्रियः। परमोद्भवस्वरूपो यो प्रेमादिगुणमूलकः परमकारुण्यरूपो यो पुरुषार्थप्रदप्रियः। प्रणतार्तिहरप्राणो पापसंहारकृत्तथा पद्मावती प्राणनाथो पापमुक्तो प्रभामयः। भव्यपूज्यो प्रमोदश्च प्रमोदात्मा पितृप्रियः मातृप्रेष्ठो प्रशान्तश्च पूर्णो प्राणस्वरूपधृत्। पूर्णावतारो पापघ्नो प्रधानपुरुषेश्वरः पूर्णशक्तिप्रार्थनार्हः पूर्णब्रह्मा सनातनः। पुष्कलो पुष्टिदः पुण्यो मृदुपङ्केरुहाननः पुरुषोत्तमो प्रसन्नश्च भाग्यदो पुण्यवर्धनः। बलदो बलमूर्तिर्यो बलबाहुर्बलेश्वरः बलदेवो बलश्रेष्ठो बलकीर्तिर्बलाकृतिः। बृहद्रूपो बृहद्व्याप्यो बृहत्पूज्यो बहुप्रदः बहुपूज्यो बृहन्नाथो बृहन्मायाकृतो बृहत्। बहुरूपो भवातीतो भक्तचिन्तार्थसिद्धिदः भक्तिप्रियो भक्तपूज्यो भक्तिदो भक्तरक्षकः। भक्तेश्वरो भक्तपालो भक्तवृन्दैर्निषेवितः भक्तैः परिवृतो भक्तबन्धुश्च भक्तमोहनः। भक्त्या सम्मोहिताकारो भक्तहृदयरञ्जनः भक्तमानसविहारो यो भक्तिमार्गप्रदर्शकः। भक्तिमुक्तिप्रदो भक्तरोगघ्नो भद्रदायकः भवदुःखहरो भद्रो भवबन्धनछेदकः। भक्तप्रेमपराधीनो भक्तानुग्रहदायकः भक्ताभयप्रदो भक्तवरदो भक्तवत्सलः। भक्तिवश्यो भयातीतो भगवती प्रियनायकः भक्तानामहदैश्वर्यदायको भक्तबान्धवः। परञ्ज्योतिप्रकाशश्च भक्तसर्वार्थसाधकः प्रियबन्धुर्प्रसन्नाक्षो भास्करो भजनप्रियः। भक्ताधीनो भक्तिबद्धो भक्तानुकम्पी च यः सदा। भाग्यप्रदो भाग्यमूर्तिर्भाग्यभोगफलप्रदः मधुरभाषी महादेवो मृदुपुष्पपदो प्रभुः। मार्गबन्धुर्मन्दहासो मदनरूपो महोजसः महाभयविनाशो यो मनोवाचामगोचरः। महाज्ञानप्रदो मोक्षवरदो मङ्गलप्रदः मन्त्रघोषप्रियो मन्त्रजपकर्मफलप्रदः। महागम्भीररूपो यो महानादो महेश्वरः महोन्नतो महत्पूज्यो महायागप्रियस्तथा। महादारिद्र्यशमनो महारोगविनाशकः महाप्रलयसाक्षी यो महोत्साहो महाबलः। महावाक्यार्थरूपश्च महाहङ्कारनाशकः महाअज्ञानशमनो महायोगीश्वरेश्वरः। मनोहरो महापुण्यो महातापप्रणाशनः महात्मा च महामुख्यो महारम्यो महोत्तमः। मोक्षवरदो मोक्षरूपो मुक्तानां परमागतिः मान्यो महाप्रसिद्धश्च मानदो मतिवर्धनः। महाबोधो महातेजा महासर्गो महालयः योगज्ञो योगसम्भूतो योगी योगस्थितिप्रदः। यतीश्वरो युगावर्तो युगकृत् युगपालकः योगी हृत्पद्मवासश्च योगी मोक्षप्रदायकः। युक्तो युगपतिर्यज्ञपावनो यज्ञवर्धनः यज्ञो यज्ञपतिर्यज्ञनिलयो यज्ञरञ्जनः। यज्ञपालो यज्ञपूज्यो यज्ञकर्मफलप्रदः यज्ञेशो यज्ञसङ्कल्पो यज्ञात्मा यज्ञसम्भवः। यथोक्तकारी यथार्थो यो यथाभूतानुभूतिदः यथाभूतसमावीक्ष्यो यद्भूतस्वीकृतात्मवान्। यशस्वी यजमानश्च यद्भूतप्रीतिबोधकः यद्भूतवीक्ष्यकृत् यद्भू यथाभूतप्रियात्मवान्। यमोपाधिविनिर्मुक्तो योगिध्येयो युगान्तकः यज्ञप्रियो यज्ञभोक्ता यज्ञाहुतिस्वरूपधृत्। यज्ञेश्वरो यज्ञरूपो यज्ञी यज्ञाहुतिप्रियः। रविमण्डलमध्यस्थो रमणीयो रसात्मकः। रञ्जनो राजवन्ध्यश्च रागशून्यो हि रक्षकः। रागादिदोषरहितो राजा राजेन्द्रपूजितः। रजःसत्त्वतमोतीतो राससङ्कीर्तनप्रियः। लोकपालश्च लोकेशो लोकानुग्रहकारकः। लोकबन्धुर्लोकनाथो लोकत्रयजनवन्दितः। लोकपावनकृत्लोकरक्षको लोकनायकः। लोकाश्रयो लोकवन्द्यो लोकालोकहितङ्करः। लोकोद्धारश्च लावण्यो लोकानां कीर्तिवर्धनः। लोकानन्दकरो लोकसृष्टिस्थित्यन्तकारणं। वरेण्यो वरदश्चैव वरदराजार्यसम्भवः। वैदर्भ्यम्बा ज्येष्ठपुत्रो वैदर्भी व्रतफलप्रदः। वागीशो वेदवेद्यश्च विजयो वरगुणालयः। वेदघोषप्रसन्नश्च वैदिकधर्मरक्षकः। वेदशास्त्रस्वरूपो वाग्वाङ्मयो वाक्शक्तिदायकः। वैराग्यमूर्तिः वैराग्यो वैराग्यानन्ददायकः। त्रिगुणात्मा त्रिलोकात्मा त्रिगुणादिविवर्जितः। विश्वेश्वरो विश्वनाथो विश्वचैतन्यदायकः। विश्वातीतो विश्ववन्द्यो विश्वरूपप्रदर्शकः। विश्वकल्याणकृद्विश्वव्यापी विश्वपावनः। विश्वप्राणो विश्वमूर्तिर्विश्वमङ्गलकारणम्। विश्वस्रष्टा विश्वदीप्तिर्विश्वात्मा विश्वसन्नुतः। विशुद्धचित्तो विष्णुश्च विभुः व्याधिहरस्तथा। विशालबुद्धिर्विज्ञानं विधाता विजयप्रदः। विशारदो विराड्रूपो विक्रमो वृद्धिदायकः। व्यापको वासुदेवो यो विप्रपूज्यो विमोचनः। विद्याप्रदो विश्वरूपो विस्तारो विमलस्तथा। विद्याधरो विशालश्च विपुलो विषमोचकः। वेदश्रुतिकरो वेदो वेदाङ्गो वेदरक्षकः। वेदात्मा वेदसम्पूज्यो वेदार्थज्ञानभास्करः। विश्रान्तो वैद्यनाथो यो वैद्यो वैभवदायकः। विघ्नध्वंसी विशोकश्च विश्वपालनतत्परः। शिवः शिवमयः शुक्लो शिवः शक्तिसमन्वितः। शून्यः शून्यात्मसम्बोधो शून्याशून्यविवर्जितः। शक्रादिदेव सम्पूज्य शरच्चन्द्रनिभाननः। श्यामलो शीतलश्चैव षड्रिपुर्विनिवारकः। चिन्तामणिस्वभक्तानां शाश्वतक्षेमवर्धनः। शश्वद्भक्त्या प्रसन्नो यो शरणागतवल्लभः। शरण्यशतरूपश्च शतकोटिजनाश्रितः। सुलभः सुप्रसन्नात्मा सत्यलोकाधिपस्तथा। सत्यलोकमहाराजा सिद्धयोगीश्वरेश्वरः। समानवर्जितः साधुः सर्वलोकप्रजापतिः। स्तुतिस्तुतो स्तोत्ररूपो स्तुवद्भ्यो मुक्तिदायकः। सर्गस्थित्यन्तकृत् सर्व अज्ञानतिमिरापहः। सच्चिदानन्दमूर्तिः सत्कर्मकृत् सत्परायणः। सच्चिदात्मा सदानन्दो सद्भक्तहृदयाश्रितः। सदानन्दस्वरूपो यो सदानन्दस्थितिप्रदः। सन्मतिदाता च सत्कार्यतत्परः सदाचारकृत्। सत्त्वो सत्त्वप्रधानश्च सत्त्वादिगुणवर्जितः। सद्गुरुः सत्स्वरूपो यो सद्बुद्धिः सद्गतिस्तथा। सिद्धिदो सिद्धसङ्कल्पः सिद्धार्थः सिद्धिसाधनः। सिद्धो सिद्धेश्वरश्चैव सिद्धारण्येश्वरस्तथा। सिद्धमार्गदर्शकः सर्वसिद्धार्चितपदाम्बुजः। सिद्धिप्रदश्च सिद्धानामुत्तमा गतिरेव च। सत्यव्रतः सत्यरूपो सत्यः सत्यपरायणः। सत्यकृत् सत्यधृत् सत्यवत्सलो सत्यवर्धनः। सत्यधर्मरतश्चैव सत्यसान्निध्यदायकः। सत्यज्ञानप्रदः सत्यधर्ममार्गानुषङ्गकः। सत्यलोकनिवासश्च सत्यपालनतत्परः। सत्यपराक्रमः सत्यज्ञानानन्दविग्रहः। सत्यसन्दर्शकश्चैव सत्यविज्ञानभास्करः। सत्यहेतुः सत्यधाता सत्यदः सत्यगोचरः। सत्याश्रयः सत्यसङ्घो सत्यानन्दस्वरूपभाक्। सत्यलक्ष्यः सत्यसाक्षी सत्यमार्गप्रबोधकः। सत्यसंस्थः सत्यमेधा सत्या सत्यविवेकदः। सत्कीर्तिः सन्मतिः सूक्ष्मो सत्यधर्मपरायणः। सेवामार्गसमाराध्यो सेवाफलविवर्धनः। सेवकः सेव्यमानश्च सेवाभाग्यप्रदायकः। शान्तिदः सुकुलोद्भूतो शाश्वतशुभलक्षणः। सुखदोषोकनाशी च संसारार्तिविनाशकः। सुमुखः सहजः सारो संशयार्णवखण्डनः। सत्त्वात्मा सत्त्वकृत् सत्त्वसागरः सकलाश्रयः। सर्वात्मा सर्ववित्सविता सकलोत्तमवन्दितः। सुभाषी शुभसम्पन्नो सुस्मितो शुभवर्धनः। सदा जयः सार्वभौमो सर्वलोकार्चितप्रभुः। स्मृतिमात्रेण सन्तुष्टो सूर्यतेजतिरस्कृतः। सम्पत्करः सदाशुतोषी सन्तुष्टः शान्तरूपधृत्। सर्वेशः शान्तमूर्तिश्च सर्वोपकारी च यस्तथा। सर्वधर्मसमायुक्तो सर्वविद्याप्रबोधकः सर्वविद्याप्रदः सर्वबन्धपाशविमोचकः। सर्वाधारः सर्वव्यापी सर्वशक्तिसमन्वितः सर्वधर्मस्वरूपो यो सर्वसत्त्वावलम्बनः। सर्वार्थसाधकः सर्वभूतानां च हिते रतः सर्वधर्ममयः सर्वभक्तगृहेषु संस्थितः। सर्वविद्येश्वरः सर्वो सर्वमङ्गलकारणं समस्तभक्तसुखदः सर्वोपद्रववारणं। सर्वरक्षाकरः सर्गो सर्वानन्दपरायणः सर्वशक्तिप्रदः सर्वहृदयाम्बुजसंस्थितः। यः सर्वशास्त्रसारो यः सर्वविद्याविशारदः सर्वकल्याणनिलयः सर्वपीडानिवारकः। स्वप्नावस्थाविनिर्मुक्तो स्वप्नदर्शनभाग्यदः स्वप्नदर्शनभक्तेष्टप्रदो सर्वपूजितः। सहजानन्दसम्पूर्णः सर्वारिष्टनिवारकः सर्वामयविनिर्मुक्तो सर्वाभीष्टप्रदायकः। सर्वदोषनिवृत्तो यो सर्वलोकहितङ्करः सर्वभूतनिवासश्च सर्वबन्धविमोचकः। सर्ववेदान्तसिद्धान्तश्रुतिस्मृतिरगोचरः सर्वभूतदयाशीलः सर्वसंशयपारगः। सर्वक्षमाकरः सर्वशान्तिकृत् सर्वमङ्गलः सर्वाङ्गसुन्दरः सर्वनाथो यः सर्ववत्सलः। सर्वधर्मप्रियः स्थूलो सर्वैकत्वप्रदर्शकः सर्वधर्मस्वरूपो यो सर्वसन्तापहारकः। सर्वकल्याणनिधिः सर्वकर्मप्रवर्तकः सर्वार्तिघ्नः सर्वश्रेष्ठो सर्वयागफलप्रदः। सर्वपापविनाशी यः सर्वैश्वर्यविवर्धनः सर्वभूतशरीरस्थो संसारार्णवतारकः। सर्वश्रेयस्करः सर्वतेजस्वी सद्गुणप्रदः सर्वदुःखहरः सर्वसौभाग्यदायकस्तथा। सर्वकर्ता सर्वहर्ता सर्वाविद्याविनाशकः सर्वयोगीकृतः सर्वसाधनाफलरूपधृत्। सगुणः सुलभाराध्यः समाधिस्थितिदायकः समयं समयातीतो समयभ्रान्तिनाशकः। हितो हृदयवासी च हेमाङ्गो हर्षवर्धनः हन्यादिपापशमनो हृद्ग्रन्थिभेदको हरिः। हरो हिरण्यगर्भश्च हर्षितो हसिताननः हिरण्मयो हिरण्यश्च हिरण्याभरणभूषितः। क्षान्तिदक्षेमदक्षेत्रो क्षेत्रज्ञो क्षामवर्जितः क्षमाशीलो क्षमारूपो क्षमागुणमहोदधिः। सुपथो सुगतश्चैव सुप्तेषु जागृतस्तथा सहस्रारस्थितो कुण्डलिन्यारोहणकार्यकृत्। तुष्टिकृद्दीर्घदृष्टायस्तीर्थो तीर्थङ्करस्तथा तिर्यगूर्ध्वमदः संस्थो तीव्रो तीव्रगुणाकरः। आद्यसेव्यश्चाद्यवन्ध्यो आधारनिलयोच्युतः सुदीप्तिमान् सुवर्णो भूपरतत्त्वविदो विद्। आत्मयुज्यप्रदः सौम्यो कमलाक्षो स्तुतिप्रियः चराचरपतिः श्रीमान् भक्तानां मुक्तिदायकः। ज्ञानेशो ज्ञानदो ज्ञानं ज्ञानात्मा ज्ञानवर्धनः ज्ञानज्ञातृज्ञेयरूपो ज्ञानामृतमहोदधिः। शरणं त्वां प्रपन्नोऽस्मि ज्ञानवैराग्यभक्तिदं दीक्षां देहि च मां पाहि भगवती प्राणवल्लभ। शरणं त्वां प्रपन्नोऽस्मि ज्ञानवैराग्यभक्तिदं दीक्षां देहि च मां पाहि भगवती प्राणवल्लभ। शरणं त्वां प्रपन्नोऽस्मि ज्ञानवैराग्यभक्तिदं दीक्षां देहि च मां पाहि भगवती प्राणवल्लभ। सच्चिदानन्दपरब्रह्मा सच्चिदानन्ददायकः सच्चिदानन्दपूर्णः सच्चिदानन्दोन्मादकृत्। मुक्तिर्मुक्तीश्वरो मुक्तो मुक्तिदो मुक्तिबोधकः श्रीभगवती समेत भगवन् जीवन्मुक्तिं प्रयच्छ मे। मुक्तिर्मुक्तीश्वरो मुक्तो मुक्तिदो मुक्तिबोधकः श्रीभगवती समेत भगवन् जीवन्मुक्तिं प्रयच्छ मे। मुक्तिर्मुक्तीश्वरो मुक्तो मुक्तिदो मुक्तिबोधकः श्रीभगवती समेत भगवन् जीवन्मुक्तिं प्रयच्छ मे। ॐ।